वीरः हनूमान् इन्द्रजितः मरणम्। परमदुःखसागरे निमग्नः रामः विभीषणेन किम् उक्तम् इति न ज्ञातवान् एव। किञ्चित्कालानन्तरं सः आत्मनः दुःखं निगृह्य विभीषणम् उक्तवान्। मित्र विभीषण, इदानीं भवता किमपि उक्तं खलु? दुःखवेगवशात् मया किमपि न अवगतम्। अतः तत् इदानीं पुनरपि वदतु तावत् इति। तदा विभीषणः पुनः उक्तवान्, भवान् विना कारणं दुःखम् अनुभवन् अस्ति। अस्मासु अपि दुःखम् उत्पादयन् अस्ति। भवतः दुःखं दृष्ट्वा शत्रवः सन्तोषम् अनुभवन्तः सन्ति। राक्षसानां संहारः, सीतायाः प्रतिप्राप्तिः च भवतः उद्देश्यः खलु। एवं तर्हि विना विलम्बं युद्धम् अनुवर्तताम्। सेनासमेतं लक्ष्मणम् इदानीम् एव निकुम्भिलायागभूमिं प्रति प्रेषयतु। इन्द्रजित् इदानीं तत्र यागं कुर्वन् अस्ति। यदि तस्य यागः निर्विघ्नं परिसमाप्येत तर्हि अस्माकं सर्वेषां मरणं निश्चितम्। तादृशम् अपूर्वं वरं सः ब्रह्मणः सकाशात् प्राप्तवान् अस्ति। यः तस्य निकुम्भलायागे विघ्नम् उत्पादयति ततः एव इन्द्रजितः मरणं भविष्यति। इन्द्रजित् मृतः चेत् रावणः नितराम् असहायः भविष्यति। लक्ष्मणः तु व्रतनिष्ठः अस्ति। यदि भवतः अनुज्ञाबलम् अपि तेन युक्तं भवेत् तर्हि इन्द्रजितः अन्तःकालः सन्निहितः इत्येव मन्तव्यम्। अतः अविलम्बेन लक्ष्मणं युद्धार्थं प्रेषयतु इति। इन्द्रजितं संहृत्य विजयी सन् आगच्छतु इति लक्ष्मणम् उक्तवान् रामः। लक्ष्मणम् अनुसृत्य गन्तुं वानरसेना भल्लूकसेना च सज्जीकृता। विभीषणः मार्गम् उपदिशन् अग्रे गतवान्। वानरसेना अग्रे गता। लक्ष्मणम् अनुसृत्य हनूमान् अपि गतवान्। प्रस्थानसमये लक्ष्मणः सुवर्णमयानि अलङ्काराणि धृत्वा कवचधनुर्बाणादीन् गृहीतवान् आसीत्। विभीषणः अपि धनुः गृहीतवान् आसीत्। ते यदा निकुम्भिलायागस्थलं गताः तदा व्यूहं विरचय्य स्थिता राक्षससेना दूरात् एव दृष्टा। विभीषणः लक्ष्मणाय राक्षससेनां प्रदर्श्य, इन्द्रजितः यागस्य समाप्तितः पूर्वम् एव एतं व्यूहं विभिद्य अग्रे गत्वा इन्द्रजितः संहारः करणीयः। अतः भवान् प्रथमम् अग्रे गत्वा व्यूहस्य भेदनं करोतु। इन्द्रजित् समीपं गच्छतु च। दिव्यास्त्राणां प्रयोगेण तस्य संहारम् अपि करोतु इति उक्तवान्। ततः वानराः भल्लूकाः च उच्चैः नादं कृतवन्तः। राक्षसाः अपि प्रतिनादं कृत्वा युद्धोत्साहं प्रदर्शितवन्तः। अनन्तरं राक्षस-वानरसेनयोः युद्धम् आरब्धम्। विभीषणः लक्ष्मणः च राक्षसान् दूरीकुर्वन्तौ अग्रे गतवन्तौ। दूरात् एव ताभ्यां कश्चन महावृक्षः दृष्टः। तं वृक्षं प्रदर्शयन् लक्ष्मणम् उक्तवान् विभीषणः। तस्य कृष्णवर्णीयस्य वृक्षस्य अधः एव इन्द्रजित् होमं कुर्वन् अस्ति। भूतबलिं समर्प्य सः यागं समापयति। यागः समाप्तः चेत् सः अदृश्यतां प्राप्य सर्वान् संहरिष्यति। अतः अस्माभिः इदानीं तस्य वृक्षस्य समीपं गन्तव्यम् इति। एतत् श्रुत्वा लक्ष्मणः धनुः गृहीत्वा महावृक्षस्य समीपं गत्वा स्थितवान्। वानरभल्लूकादयः तम् अनुसृत्य गतवन्तः। अत्रान्तरे युद्धं कर्तुम् आगतं लक्ष्मणं दृष्ट्वा क्रुद्धः इन्द्रजित् रथम् आरुह्य अग्रे आगतवान्। राक्षसाः ऋत्विजः इतोपि आहुतिः अर्पयन्तः एव आसन्। लक्ष्मणः उग्रस्वरेण इन्द्रजितम् उक्तवान्, भवता सह युद्धं कर्तुम् आगतवान् अस्मि, अतः सन्नद्धः भवतु इति। लक्ष्मणं कोपेन पश्यतः इन्द्रजितः दृष्टिः पार्श्वे स्थितस्य विभीषणस्य उपरि पतिता।
सः महता क्रोधेन विभीषणं पश्यन् आये कुलद्रोहिन् भीरो राक्षसकुले जातः अपि भवान् कुलहितं विस्मृत्य राक्षसानां संहारार्थं प्रयत्नं कुर्वन् अस्ति। एतद् भवतः जन्मस्थलं, मम पिता भवतः भ्राता। एवं स्थिते अपि अस्मान् विरुध्य युद्धं कुर्वन् अस्ति खलु। धिक् भवन्तम्, कुलधर्मं परित्यज्य स्नेहितान् आत्मीयान् कुलबान्धवान् च संहर्तुम् उद्युक्तः नीचः भवान्। अविवेकी भवान् शत्रूणां दासः जातः अस्ति। कुलबान्धवाः भवन्तं निन्दन्ति, सज्जनाः भवन्तं धिक्कुर्वन्ति। शत्रूणां स्नेहः न स्थिरः, यावत् इष्टसिद्धिः तावत् शत्रवः भवता सह स्नेहेन व्यवहरन्ति, अनन्तरं भवन्तं तृणीकुर्वन्ति। मम यागस्य रहस्यं जानन् लक्ष्मणं युद्धार्थं प्रेरितवान् भवान् एव। बन्धुहितनाशकम् एतादृशं कृत्यं कोऽपि विवेकी कर्तुं न अर्हति। धिग्भवन्तं, धिग्भवतः विवेकम् इति बहुधा निन्दितवान्। एतत् सर्वं श्रुत्वा अपि अविचलितः विभीषणः उक्तवान्, आये अलं व्यर्थभर्त्सनेन। अहं सदा धर्मपक्षपाती इति भवान् जानाति एव। मया सम्यक् बोधिते अपि भवतः पिता अधर्ममार्गं न परित्यक्तवान्। अन्ते अनिवार्यतया मया धर्ममार्गवलम्बी रामः आश्रितः। भवतः पिता स्वस्य दुष्कृत्यस्य फलं स्वयम् अनुभवन् अस्ति। पितुः पक्षम् अवलम्बतः भवतः नाशः निश्चितः। मरणसमीपे स्थितस्य निन्दनेन किम्? मायासीतां संहरन् भवान् रामलक्ष्मणयोः अपमाननं कृतवान्। रामं लक्ष्मणं वा धिक्कृत्य लोके को वा जीवेत्? भवतः अन्तिमक्षणाः सन्निहिताः। अचिरात् एव यमलोकस्य अतिथिः भविष्यति भवान् इति। इन्द्रजित् लक्ष्मणं दृष्ट्वा उक्तवान्, अये मां युद्धार्थम् आह्वयतः भवतः कियत् धार्ष्ट्यम्। ह्यः रात्रौ मम पराक्रमः अंशतः भवता दृष्टः आसीत् खलु। तदा अनुभूतः पराजयः किं विस्मृतः, अथवा विनाशकालीना विपरीतबुद्धिः प्राप्ता वा? यदि प्राणाः प्रियाः स्युः तर्हि इतः निर्गच्छतु इति। अये किं प्रलपनेन? भीरवः बहुधा जल्पन्ति, वीराः च शस्त्रैः उत्तरं यच्छन्ति। यदि भवान् वीरः स्यात् तर्हि युद्धार्थं सन्नद्धः भवतु इति उक्तवान् लक्ष्मणः। इन्द्रजित् धनुषि बाणान् संयोज्य निरन्तरं बाणवर्षणं कृतवान्। लक्ष्मणस्य शरीरं रक्तसिक्तं जातं। लक्ष्मणः अपि बाणप्रयोगं निरन्तरं कृतवान्। इन्द्रजित् अपि व्रणितः जातः। एवं व्रणितौ अपि तौ उभौ निरन्तरं युद्धं कुरुतः। लक्ष्मणस्य केचन बाणाः राक्षसऋत्विजः अधः अपातयत्। किञ्चित् कालं यदा युद्धं प्रवृत्तं तदा इन्द्रजितः मुखे म्लानता दृष्टा विभीषणेन। सः लक्ष्मणम् उक्तवान्, लक्ष्मण, इन्द्रजितः मनसि भीतिः उत्पन्ना दृश्यते। सः श्रान्तः अस्ति अपि। अतः तस्य संहारार्थं एषः सुसमयः इति। तदा लक्ष्मणः घोराणि अस्त्राणि निरन्तरं प्रयुक्तवान्। बाणप्रहारेण व्रणितः इन्द्रजित् मूर्छां गतवान्। अल्पे एव काले सचेतनः इन्द्रजित् झटिति उत्थाय अभिमुखं स्थितं लक्ष्मणम् उद्दिश्य बाणवर्षणं कृतवान्। विभीषणम् उद्दिश्य अपि तेन बाणाः प्रयुक्ताः, किन्तु तैः बाणैः लक्ष्मणः अल्पाम् अपि पीडां न अनुभूतवान्। अये इन्द्रजित्, येषां चित्तविभ्रमः जातः ते एवम् आक्रमणे बाणप्रयोगं कुर्वन्ति, न तु रणनीतिज्ञाः वीराः इति उक्त्वा लक्ष्मणः अपि बाणप्रयोगम् अनुवर्तितवान्। इन्द्रजितः कवचादयः लक्ष्मणेन चूर्णीकृताः।
तस्य शरीरतः रक्तधारा स्रवति स्म। इन्द्रजितः रथः अपि भग्नः। झटिति राक्षसाः अन्यं रथम् आनीय दत्तवन्तः। इन्द्रजित् तं रथम् आरुह्य युद्धम् अनुवर्तितवान्। रथादीनां भङ्गतः इन्द्रजितः कोपः पराकाष्ठां गतः आसीत्। अतः सः घनघोरं युद्धं कुर्वन् लक्ष्मणस्य कवचस्य अपि भेदनं कृतवान्। उभौ अपि समानतया युद्धं कुरुतः स्म। मदीयैः मन्त्रिभिः सह गत्वा मया अपि युद्धं करणीयम् इति निश्चित्य विभीषणः वानरान् उद्दिश्य उक्तवान्। मित्राणि, रावणस्य एकमात्रसहायः इन्द्रजित्। यदि एषः अपि संहृतः भवेत् तर्हि रावणः असहायः निरायुधः च भविष्यति। महान्तः राक्षसवीराः एव मारिताः भवद्भिः। अतः इन्द्रजितः मारणं न दुस्साध्यम्। एतस्य मारणं वस्तुतः मया कर्तुं शक्यम्, किन्तु एषः मम पुत्रतुल्यः। अतः एतस्य साक्षात् मारणं न उचितम्। वयम् इदानीम् इन्द्रजितः साहाय्यिकां सेनां नाशयाम, ततः केवलस्य तस्य मारणं चिन्तयाम। सर्वे उत्साहेन राक्षससेनायाः मारणे उद्युक्ताः भवन्तु इति। एतत् वचनं श्रुत्वा वानरवीराः द्विगुणितेन उत्साहेन राक्षससेनायाः उपरि आक्रमणं कृतवन्तः। विभीषणः तन्मन्त्रिणः चापि युद्धे उद्युक्ताः अभवन्। अत्रान्तरे लक्ष्मणः इन्द्रजितः रथस्य सारथेः शिरः कर्तितवान्। तदा इन्द्रजितः स्वयम् एव रथम् अपि चालयन् युद्धं कृतवान्। इन्द्रजितः एतत् अपूर्वं सामर्थ्यं दृष्ट्वा वानरवीराः अपि आश्चर्यचकिताः। एतम् एव सदवकाशं भावयन् लक्ष्मणः पुनरपि बाणवर्षणं कृतवान्। इन्द्रजितः मुखे म्लानता स्फुटं दृष्टा। एतां म्लानतां लक्षितवतां वानराणाम् उत्साहः प्रवृद्धः। ते उत्साहेन युद्धं कृतवन्तः। प्रमाथिः शरभः रभसः गन्धमादनश्चेति चत्वारः वानरवीराः युगपत् आक्रमणं कृत्वा इन्द्रजितः रथस्य अश्वान् मारितवन्तः। अश्वाः रक्तं वमन्तः अधः पतिताः सन्तः प्राणान् अत्यजन्। तदा इन्द्रजित् झटिति भूमौ स्थित्वा युद्धम् अनुवर्तितवान्। राक्षसाः तं परितः तिष्ठन्तः तस्य रक्षणं कृतवन्तः। भवन्तः युद्धं कुर्वन्तः तिष्ठन्तु, अहं रहसि राजधानीं प्रतिगत्य अपरं रथम् आरुह्य आगमिष्यामि इति राक्षसान् उक्त्वा इन्द्रजित् मन्दं ततः निर्गत्य लङ्कां प्राप्तवान्। उत्तमं रथम् आरुह्य वेगेन रणरङ्गं प्रति आगतवान्। अल्पेन एव कालेन अन्यं रथम् आरुह्य प्रत्यागतम् इन्द्रजितं दृष्ट्वा लक्ष्मणः विभीषणः च आश्चर्यचकितौ। नूतनं रथम् आरुह्य आगतः इन्द्रजित् वानरसेनां धूलिसात् कर्तुम् उद्युक्तः अभवत्। एतद् दृष्ट्वा लक्ष्मणः क्रोधेन इन्द्रजितः हस्ते स्थितं धनुः भञ्जितवान्। तस्य सारथेः शिरः कर्तितवान्। तथापि धैर्यच्युतिम् अप्राप्नुवन् इन्द्रजित् युद्धं कुर्वन् एव आसीत्। सः विभीषणं व्रणितं कृतवान्। विभीषणः स्वगदया इन्द्रजितः रथस्य अश्वान् मारितवान्। अनन्तरम् इन्द्रजित् लक्ष्मणः च परस्परम् उद्दिश्य दिव्यास्त्रं प्रयुक्तवन्तौ। अन्ते लक्ष्मणः ऐन्द्रास्त्रं प्रयुक्तवान्। तच्च अस्त्रम् इन्द्रजितः शिरः अकर्तयत्। इन्द्रजितः मरणं दृष्ट्वा विभीषणः वानरवीराः च सन्तोषेण उच्चैः सिंहनादं कृतवन्तः। वानराः महता उत्साहेन राक्षससेनां संहारार्थम् उद्युक्ताः अभवन्। एतस्मात् भीताः राक्षसाः ततः पलायितवन्तः। इन्द्रजितः संहारं कृतवन्तं लक्ष्मणं सन्तोषेण श्लाघितवन्तः वानराः।
लक्ष्मणः रामसमीपं गत्वा नमस्कृत्य विनयेन स्थितवान्। तदा रामः लक्ष्मणं प्रीत्या आलिङ्ग्य, लक्ष्मण, रावणस्य प्रबलं साहाय्यं संहृतवान् भवान्। इन्द्रजिताविरहितः रावणः शक्तिहीनः संवृत्तः। इतः परं रावणस्य संहारे न क्लेशः इति उक्त्वा सुषेणं सूचितवान् यत् लक्ष्मणस्य शरीरे जातानां व्रणानां योग्या चिकित्सा करणीया इति। सुषेणः हनुमता आनीतानां मूल्यानां साहाय्येन लक्ष्मणं व्रणरहितं कृतवान्। व्रणिताः वानराः अपि व्रणरहिताः जाताः, मृताः च उज्जीविताः अभवन्। राक्षसाः केचन धावन्तः गत्वा रावणम् इन्द्रजितः वधं निवेदितवन्तः। एतां दारुणां वार्तां श्रुत्वा रावणः मूर्छां गतः। अल्पे एव काले सचेतनां प्राप्य सः इन्द्रजितं स्मरन् दीर्घकालं यावत् विलापं कृतवान्। क्रमशः तस्य शोकः क्रोधरूपेण परिवृत्तः। इदानीं सीतायाः संहारः एव उचितः इति सः निश्चितवान्। सः समीपे स्थितान् राक्षसान् उद्दिश्य, मम पुत्रः इन्द्रजित् वानरसेनायाः पुरतः मायासीतां संहृतवान् आसीत्। अहम् इदानीं वास्तविकीं सीताम् एव संहरिष्यामि। पुत्रनाशेन मया यथा शोकः प्राप्तः तथा पत्नीनाशेन रामः अपि शोकसागरे पततु नाम इति उक्त्वा रौद्ररूपं धृत्वा खड्गम् आकृष्य हस्तेन गृहीत्वा अशोकवनं प्रति प्रस्थितवान्। एतां वार्तां श्रुत्वा मन्दोदरी रावणमन्त्रिणः च आगत्य रावणस्य गमनं निवारितवन्तः। इदानीं वा सीतां रामाय समर्प्य सर्वनाशात् मुक्तिं प्राप्नोतु इति रुदती हितं बोधितवती मन्दोदरी। सीता मारिता चेत् किमपि साधितं न भवति। वास्तविकः शत्रुः रामः। अतः रामविषये क्रोधः उचितः, न तु अबलायाः सीतायाः विषये इति बोधितवन्तः मन्त्रिणः। सत्यम्, रामस्य संहारः एव मम कर्तव्यम् इति अवगच्छन् रावणः अशोकवनं प्रति गमनं परित्यज्य लङ्कायागं कर्तुं मतिं कृतवान्। अनुवर्तते।